गन्धद्वारामिति गन्धं निक्षिप्य गन्धद्वारान्धरादर्शान् नित्यपुष्पाङ्गरीषिणीं ईश्वरीं सर्वभूतानां तामिहोपक्ष्ये श्रियं याः फलनीरिति फलानि निक्षिप्य याः फलिनीर्या अफला अपुष्पायाष्टपुष्पिणीः बृहस्पति प्रसूता स्थानो मुञ्चन्त्वगोहसः याः फलानि निक्षिप्य हिरण्यरूपैति हिरण्यं निक्षिप्य हिरण्यरूपस्य हिरण्यसद्रूपान्नपात्सेति हिरण्यवर्णः हिरण्ययात् परियोनेर्निषद्या हिरण्यदत्यन्नमस्मै सहिरत्नानिति नवरत्नानि निक्षिप्य सहिरत्नानि दाशुषे सुवाति सविता भगः तं भागं चित्रमीमहे अश्वत्थेवैति पंचत्वक्पल्लवान् निक्षिप्य अश्वत्थेवो निषदनं पर्णेवो वसतिः कृता गोभाज इत्किला सत यत्सनवत पूरुषं पूर्णादर विपरापत सुपूर्णा पुनरापत वस्नेव विक्रीणावः इषमूर्जगोशतक्रतो इमं मे वर्णश्रुधि हवमत्या च मृडया त्वामवस्युराचके प्राक्कलशे ओं भूः वर्णमावाहयामि ओं भुवः वर्णमावाहयामि ओं सुवः वर्णमावाहयामि ओं भूर्भुवस्वः वर्णमावाहयामि स्थापयामि पूजयामि वास्तोष्पदे प्रदयानि यस्मान् स्वावेशो अनमीव भवानः यत्वेमहे प्रदन्नो यस्पशन्न एकदद्विपदे चतुष्पदे दक्षिणकलशे ओं भूः वास्तुपुरुषमावाहयामि ओं भुवः वास्तुपुरुषमावाहयामि ओं सुवः वास्तुपुरुषमावाहयामि ओं भूर्भुवस्वः वास्तुपुरुषमावाहयामि स्थापयामि पूजयामि ओं ब्रह्मजिज्ञानं प्रथमं पुरस्ताद्विषीमतस्रुचो वेन आवः स बुद्ध्या मास्य विष्टा सदस्तयो निमसदस्तविवः